क्षीरोदन्वप्रदेशे शुचिमणिविलसत्सैकतैर्मौक्तिकानां मालाक्लुप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरदभ्रैरुपविरचितैर्मुक्तपीयूषवशैः आनन्दीना पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूपादव्यस्य नाभिर्व्यदसुरनिलश्चन्द्रसूर्यौच्यनेत्रैः कर्णावाशशिरोद्योर्मुखमपि दहनो यस्य वास्तीयमब्धिः अन्तस्थं यस्य विश्वं सुरनरखगोपोखिगन्धर्पदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं सकलसहुतं मेघवर्णं शुभाङ्गं लक्ष्मीकान्तं कमलनयनं योगिज्ञानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं। तिरुपति। ಓಂ ನಮೋ ವೆಂಕಟೇಶಾಯ. ಓಂ ನಮೋ ವೆಂಕಟೇಶಾಯ. ಓಂ ನಮೋ ವೆಂಕಟೇಶಾಯ.